Shri Prativadi Bhayankara Annan Vedantachari. He is a well-known Sanskrit and Tamil scholar in 14th and 15th century. He has composed the famous Shri Venkateshwara Suprabhatam. It contains of total 4 components. Venkateshwara Suprabhatam proper and Shri Venkateshwara Prapatti, Shri Venkateshwara Mangala Shashanam and Shri Venkateshwara Stotram. All together these 4 hymns contain around 80 slokas. Now I try to narrate them at a stretch. So we all know it is very nice to listen to Shri Venkateshwara Suprabhatam, but it is very good for our cognitive functions. If you learn and sing them daily, every day for 10 minutes, it is very useful to increase our cognitive reserve and decreases the incidence of Parkinson's disease and senile dementia, and decreases the death rate by 2% every year. So it's very useful. Learning is a special exercise for our brain. कौसल्या सुप्रजा रामपूर्वा संध्या प्रवर्तते उत्तिष्ठ नरसार्थूला कर्तव्यं दैवमाह्निकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु मातः समस्तजगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनिश्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथ दयिते दयानिधे अत्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखरविभो तव सुप्रभातम् पञ्चाननाब्जभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति भाषापतिं पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम् ईषत्प्रफुल्लसरसीरुहनारिकेलपूगद्रुमादिषु मनोहरपालिकानाम् आवातिमन्दमनिलः सह दिव्यगन्धै शेषाद्रिशेखरविभो तव सुप्रभातम् उन्नील्यनेत्रयुगमुत्तमपञ्जरस्थाः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमधकेलिशुकाः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम् तन्त्री प्रकर्ष मधुरस्वनया विपञ्च गायित्यनन्तचरितं तव नारदोऽपि भाषा समग्रमसत्कृतचारुरम्यं शेषाद्रिशेखरविभो तव सुप्रभातम् भृङ्गावले च मकरन्दरसानुविद्धजङ्घारगीतनिनदैः सह सेवनाय निर्यात्युप
नृपान्तसरसि कमलोधरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातं योषागणेन वरदग्निविमध्यमाने घोषालयेषु दधिमन्तनतीव्रघोषाः रोषात् कलिं विदधते ककुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम् पद्मेशमित्रशतपत्रगतालिवर्गाः हर्तुं श्रियं कुवलयश्च निजाङ्गलक्ष्माः भेरीनिनादमिव बिभ्रति तीव्रनादं शेषाद्रिशेखर विभो तव सुप्रभातम् श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीमन्नभीष्ट श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीस्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीशेषशैलगरुडाचलवेङ्कटाद्रिनारायणाद्रिवृषभाद्रिवुषाद्रिमुख्याम् आख्यां त्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम् सेवा पराशिवसुरेश कृशानुधर्मरक्षोऽम्बुनाद पवमानधनादिनादाः बद्धाञ्जलिप्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम् धाटीषुदेति हगराज मृगादिराज नागादिराज गजराज हयादिराजाः स्वस्वाधिकारमहिमाधिकमर्थयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् सूर्येन्दुभौमबुधवाक्पति काव्यशौर्यस्वर्भानुकेतु दिविशत्परिषत्प्रधानाः त्वद्दासदासचरमावदिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम् तत्पादधूलिभरितत्स्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकलनया कुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमाश्रयन्त मर्त्यामनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीभूमिनायकदयादिगुणामृताब्दे देवादिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्ग्रे श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीपद्मनाभपुरुषोत्तमवासुदेव वैकुण्ठमाधवजनार्दनचक्रपाणे श्रीवत्सचिह्नशरणागतपारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम् कन्दर्पदर्पहरसुन्दरदिव्यमूर्ते कान्ताकुचाम्बुरुहकुट्मललोलदृष्टे कल्याणनिर्मलगुणाकरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्
मीनाकृते कमठकोलनृसिंहवर्णिन् स्वामिन् परश्वतपोधन रामचन्द्र शेषांश राम यदुनन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम् एलालवङ्गघनसार सुगन्धितीर्थं दिव्यं वियत्सरितु हेमघटेषु पूर्णं धृत्वा जवैधिकशिखामणयः प्रहृष्टा तिष्ठन्ति वेङ्कटपते तव सुप्रभातम् भाष्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैककुबो विहङ्गा श्रीवैष्णवा सततमर्तितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कटसुप्रभातम् ब्रह्मादयासुरवरः समहर्षयस्ते सन्तः सनन्दनमुखास्त्वदयोगिवर्याः धामाश्रयन्ति तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम् लक्ष्मीनिवास निरवध्य गुणैकसिन्धो संसारसागर समुत्थरणैकसेथो वेदान्तवेज निजवैभव भक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम् इत्थं वृषाचलपतेरिह सुप्रभातं हेमानवा प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते. So this is total Shri Venkateshwara Suprabhatam, properly known as Shri Venkateshwara Suprabhatam, total 29 stanzas. Now I sing Shri Venkateshwara Mangala Shashanam. So it contains about 18 stanzas, I think. श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलं लक्ष्मीनिवास निरवध्य श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलं लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां श्रीनिवासाय मङ्गलं श्रीवेङ्कटाद्रिशृङ्गाङ्ग्रमङ्गलाभरणाङ्ग्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावय सौन्दर्य संपदा सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलं नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलं स्वतः सर्वविधे सर्वशक्तये सर्वशेषिने सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलं परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम् आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्यमृतरूपाय वेङ्कटेशाय मङ्गलम् दयामृततरङ्गिन्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम् श्रद्भूषान्तरहेतीनां सुषमावहमूर्तये सर्वार्ति
शमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामी पुष्करिणीतटे रमया रममानाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय वेङ्कटेशाय मङ्गलम् मङ्गलाशासनपरै मदाचार्यपुरोगमै सर्वे च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलम्. So this is Shri Venkateshwara Mangala Shasanam. So now I am going to recite Shri Venkateshwara Stotram. कमलाकुचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते सचतुर्मुखषण्मुखपञ्चमुखप्रमुखाखिल दैवतमौलिमने शरणागतवत्सलसारणिदे परिपालय मां वृषशैलपते अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतै भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे अधिवेङ्कटशैलमुदारमतेर्जनताभिमतादिकदानरतात् परदेवतया गदिता निगमै कमलादयितान्न परं कलये कलवेणुरवावशगोपवधूशतकोटिवृतात् स्मरकोटिसमात् प्रतिपल्लविकाभिमता सुखदात् वसुदेवसुतान्न परं कलये अभिरामगुणाकरधाशरथे जगदेकधनुर्धर धीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलदे अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरुहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघशरम् अपहाय रघुद्वहमन्यमहं न कथञ्चन जादु भजे विना वेङ्कटेशं ननाथो ननाथत् सदा वेङ्कटेशं स्मरामि हरे वेङ्कटेश प्रसीद प्रियं वेङ्कटेश प्रयच्छ अहं दूरदस्ते पदाम्भोजयुग्मः प्रणामे छया गच्छ सेवां करोमि सहृत्सेवया नित्यसेवां फलत्वं प्रयच्छ प्रभो वेङ्कटेश अज्ञानिनामया दोषान् अशेषान् विहितान् हरे क्षमस्व अज्ञानिनामया दोषान् अशेषान् विहितान् हरे सहृत्सेवया नित्यसेवां फलत्वं प्रयच्छ प्रभो वेङ्कटेश सहृत्सेवया नित्यसेवां फलत्वं प्रयच्छ प्रभो वेङ्कटेश सहृत्सेवया नित्यसेवां फलत्वं प्रयच्छ प्रभो वेङ्कटेश क्षमस्वत्वं शेषशैलशिखामणे. So this is Shri Venkateshwara Stotram. I think I have committed 2-3 mistakes in the last 2 stanzas. Now I am going to sing Shri Venkateshwara Prapatti. It contains
Total 16 stanzas. It is very difficult. ఈశానాం జగతోష వెంకట ఈశానాం జగతోష వెంకటపతేర్విష్ణోం పరాం ప్రేయసీం తత్వక్షస్థలప ఈశానాం జగతోష వెంకటపతేర్విష్ణోం పరాం ప్రేయసీం తత్వక్షస్థలనిత్యవాసరసికాం తత్శాంతి సంవర్ధినీం పద్మాలంకృతపాణిపల్లవయుగాం పద్మాసనస్థాం శ్రియం వాత్సల్యాదిగుణోజ్వలాం భగవతీం వందే జగన్మాతరం శ్రీమన్కృపాజలనిధే కృత సర్వలోక సర్వజ్ఞశక్త నతవత్సల సర్వశేషిన్ స్వామిన్ సుశీల సులభాశ్రిత పారిజాత శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే ఆనూపురార్జిత సుజాత సుగంధి పుష్ప సౌరభ్య సౌరభకరౌ సమసన్నివేశౌ సౌమ్యౌ సదానుభవనేపి నవానుభావ్యౌ శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే సద్యో వికాసి సముదిత్వర సాంద్రరాగ సౌరభ్య నిర్భర సరోరుహ సామ్యవార్తాం సమ్యక్షు సాహసపదేషు విలేఖయంతౌ శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే రేఖామయధ్వజ సుధాకలశాతపత్ర వజ్రాంకుశాంబురుహకల్పక శంఖచక్రై భవ్యైరలంకృతతలౌ పరతత్వచిహ్నై శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే తామ్రోధరజ్యుతిపరాజిత పద్మరాగౌ బాహ్యైర్మహోభిరభిభూత మహేంద్రనీలౌ ఉద్యన్నకాంసు బిరుదస్థ శశాంకభాసౌ శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే సప్రేమభీతి కమలాకర పల్లవాభ్యాం సంవాహనేపి సపతిక్లమమాదధానౌ కాంతానవాస్మానసగోచర సౌకుమార్యౌ శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే లక్ష్మీమహీతదనురూప నిజానుభావని నీలాది దివ్య మహిషీకర పల్లవానాం ఆరుణ్య సంక్రమణ తక్కిల సాంద్రరాగౌ శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే నిత్యాశ్రితాయ నిరవధ్య లక్ష్మీమహీత నిత్యాశ్రితాయ నిరవధ్య గుణాయ తుభ్యం One stanza I am not able to recollect. Next stanza I will. విష్ణో పదే పరమయుత్యుదిత ప్రశంసౌ యౌ మద్భవుత్స ఇతి భోగ్యతయాప్యుపాతౌ భూయస్తదేతు తవ పాణితల ప్రతిష్ఠౌ శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే పార్థాయ తత్సదృశ సారథినాత్వయైవ యౌ దర్శితౌ స్వచరణౌ శరణం వ్రజేతి భూయోపి మహ్యమిహతౌ కరదర్శితౌ తే శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే మన్మూర్తికాళియ ఫనే వికటాటవీషు శ్రీవేంకటాద్రిశిఖరే శిరసి శ్రుతీనాం చిత్తేప్యనన్య మనసాం సమమాహితౌ తే శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే
अम्लानहृष्यधवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिल मनोनयनौ तवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. प्रायः प्रपन्नजनता प्रथमावगाह्यौ मातस्थनाविव शिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. सत्त्वोत्तरै सततसेव्यपदाम्बुजेन संसारतारकदयार्द्रदृगञ्चलेन सौम्यौपयन्तृमुनिनामवदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये. नित्याश्रिताय श्रीशश्रिया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवध्यगुणाय तुभ्यं शां किं करो वृषगिरीश न जातु मह्यम्. So my cognitive capacity has become zero because of complete recollection of the slokas. So I think I have missed one sloka in the Sri Venkateshwara Prapatti. Lakshmi Mahita. I am not able to recollect still. So it's very good for our central neurons to learn and sing this type of Sanskrit slokas. The focus and concentration increases, our cognitive reserve increases, our long-term memory increases due to release of the hormone dopamine. So it's very useful. So I want to so it's very nice. Yes, Shri Prativadi Bhayankara Annan Vedantachari. So is actually compared to his knowledge, it's very easy to learn. Actually it is very difficult to learn, very difficult to write this type of slokas with meaning and with rhythm. And there are many Pandits who can narrate all the thousands of slokas from Bhagavad Gita and Ramayana, Mahabharata also. So that means if we keep on learning, our central neurons are like children. If we keep on teaching them, they keep on learning. So like that our cognitive reserve increases. So research says that if we learn daily something new and good things every day, the death rate decreases by 2% every year. So lifespan increases. So just like yoga drills, jogging is good for our physical body, and meditation and thought processing is good for our brain. This learning is a special exercise. This learning, what it does, it strengthens the already existing connections between the central neurons, and they develop new connections also will develop. And it is like learning is like a fertilizer for our central neurons. And there is one chemical gets released. I am not able to recollect that because
Now I am completely blank. Okay, thank you.